श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः। अथ दशकम् अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपदाङ्घ्रिगाश्रमी पुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलं कुलटां मदाकुलां स्वदः प्रशान्तोऽपि तथा हृदाशयः स्वधर्ममुत्सृत्य तया समारमन् अधर्मकारी दशमी भवन् पुनग ददौ भवन्नाम युधे सुधेरधिम् समृत्य काले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् प्रिया पुरामणत्वत् स्मृति वासनाफलात् जुहावनारायण नामकं सुदम् तुराशयस्यापि तथात्वनिर्गतत्वतीय नामाक्षरमात्रवैभवात् पुरो बिभेदुर्भवदीय पार्षताः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्भाष्य विघर्षतु पठान् विमुञ्चतेत्यारुरुदुर्बलादमी निवारितास्ते च भवज्जनैस्तथा ततीय पापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृते विभोदण्ड नमस्ति पण्डिताग न निष्कृतिः विदिता भवातृषाम् इति प्रभोत्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्या विहिता वृतातयः पुनन्ति पापन्ननुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति त्वयिम् इति प्रभोत्वत्पुरुषा बभाषिरे अनेन भूजन्म सहस्रकोटिभिः कृतेषु पापेष्वभिनिष्कृतिकृताः यदग्रहीनाम भयाकुलो हरे इति प्रभोत्वत्पुरुषा बभाषिरे ऋणाम भूत्याभिमुकुन्दकीर्तनम् दहत्य गौकान् महिमास्य तादृशः यदाग्निरेदांसि यदौषधं गदा इति प्रभोत्वत्पुरुषा बभाषिरे इति हृदैर्याम्य पटैरपाश्रुते भवत्पटाञ्च गणे तिरोदिहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदन् प्रापि भवत्पटैरसौ स्वकिङ्करावेद शङ्कितो मयमग स्वतङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिक्षतु तुच्छकैः सदैव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतिदशकं समाप्तम्। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरु भगवन् नमस्ते। अथ श्रीमन्नारायणीयं त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरोऽपि दक्षग त्वत्सेवनौ व्यतितसक्तविवृत्तिकामग आविर्बभूविद तथालसतष्टबाहुः तस्मै वरं ददितताञ्च वधूमसिग्निम् तस्यात्मजात्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मात्रमापुः नैकत्र वाशमृषैः ममोच शापं भक्तो श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषयेशं मुमोच शापं भक्तोत्तमस्वरुषि रनुग्रहमेव मेने षष्ट्या ततो दुहितृभिसृजतः कुलौकान् दौहित्रसूनुरतस्य सद्विश्वरूपः त्वत्सोत्रवर्णिदं मजापय तिन्द्रमाजौ
देवत्वतीय महिमा खलु सर्वजैत्रः प्राक्सूरसेन विषये किल चित्रकेतुः पुत्रा गृहादि नृपतिरङ्गरसप्रभावात् लब्ध्वैह पुत्रमदतत्र हदे सपत्नी सङ्घैरमुह्य तव शस्तव माययासौ तन्नारतस्तु मङ्गीरसा तयालुः सम्प्राप्य तावदुपदर्श्य सुदस्य जीवम् कस्यास्मि पुत्र इति तस्य पिरा विमोहम् त्यक्त्वा त्वदर्शनविधौ नृपतिञ्जयुङ्क्त स्तोत्रम् च मन्त्रमपि नारदतोत लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सखि सप्तरात्रे लब्ध्वाप्यकुण्ठमधिरन्व भजद्भवन्तम् तस्मै मृळाणधवलेन सहस्रशीर्ष्णा रूपेण भक्तनुदिसिक्तगणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः तत्त्वात्मतत्त्वमनुभृत्य तिरोदतात त्वद्भक्तमौलिरतसोऽपि स लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणकनन् तव सुन्दरीभिः सङ्घादिरेकरहितो ललितम् चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नग नूनं स्वरूप्य गिरिमाप्य महत्समाजे निःशङ्गमङ्गकृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन् मयाभिषेपे निःशम्भ्रमस्तवय मयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोगी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरभिप्रममपास्य ततः पतन्ते त्वत्सेवनेन दुधिरिन्द्रवतोऽत्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽपि लेपे तुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्तव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते।